श्री शनि स्तोत्रम्। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः। छाया गर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान्। एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुनामाष्टकम्। पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः। उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः। राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः। केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनामा दीर्घांगो बहुरूपवान्। स्कन्धरूपतनुः केतुर्महाभीमग्रहोऽग्रः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा। केतूनाञ्चारुनामानि कथितानि मया तव। केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा। धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं। पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवं। दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः। पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीविष्णोः शतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं
निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलीक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं श्रीराहुनामाष्टकम् पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्न शोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः श्रीकेतुस्तोत्रं संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः श्रीविष्णोः सतनाम स्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं
वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम् श्रीराहुनामाष्टकम् पीयूषपायीमस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्न शोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः श्रीकेतुस्तोत्रम् संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कंधरूपतनुः केतुर्महाभीमग्रहो ग्रह शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः
पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियम् पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवम् दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीविष्णोः सतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भूद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलीक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमाप्नुयात् चन्द्रायणसहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय
यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं। श्रीराहुनामाष्टकम्। पीयूषपायीमस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः। राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्न शोन्वितः। केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा। केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा। धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीविष्णोः शतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलीक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं
सर्वपापप्रणाशनम्। यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः। सर्वपापविशुद्धात्मा विष्णु सायुज्यमाप्नुयात्। चन्द्रायणसहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः। अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः। छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान्। एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः। एतानि शनिनामानि यः पठेत् प्रियतो नरः। तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत्। शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजम्। प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवम् तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणम्। श्रीराहुनामाष्टकम्। पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः। उपरागग्रह पुण्यचरित्रः पुत्रवद्भयः। राहुनामाष्टकमिदं राहुप्रीतिकरं परम्। यः पठे शृणुयाद्वापि राहुर्दोषैर्न शोन्वितः। केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः। श्रीकेतुस्तोत्रम्। संहिकेयो धूमनामा दीर्घाङ्गो बहुरूपवान्। स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः। शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा। केतूनाञ्चारुनामानि कथितानि मया तव। केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च। नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः। पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः। नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः। प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा। धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियम्। पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम्। अन्तकाले च गङ्गायां मरणं ददते ध्रुवम्। दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः। पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीविष्णोः शतनाम स्तोत्रम्। नारद उवाच। ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं
भीमं रौद्रं भूद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णु मानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलीक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमाप्नुयात् चन्द्रायणसहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं श्रीराहुनामाष्टकं पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्नशोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः श्रीकेतुस्तोत्रम् संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कन्धरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनाञ्चारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे
ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीविष्णोः सतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भूद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशिसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलीक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुं इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः सूर्यपुत्रः शनिः श्यामो मन्दो मन्दः शनैश्चरः छायागर्भोद्भवो वीरो दीर्घवक्त्रः प्रतापवान् एकाक्षः सर्वसञ्चारी दीर्घवासी शुभाक्षरः एतानि शनिनामानि यः पठेत् प्रियतो नरः तस्याष्टमगतोऽप्येष भवेदेकादशस्तवत् शनिवारे तु सम्पूज्य शनिं सूर्यसुतं नरः लभते वाञ्छितं सर्वं ग्रहारिष्टविनाशजं प्रत्यहं प्रातरुत्थाय यः पठेत्तु शनैः स्तवं तस्य सर्वे ग्रहाः साधु भवन्ति सुखदायकाः इति ते कथितं विप्र शनिस्तोत्रं महद्गुणं श्रीराहुनामाष्टकम् पीयूषपायी मस्ताख्यो राहुर्भिन्नगतिस्तमः उपरागग्रह पुण्य चरित्रः पुत्रवद्भयः राहुनामाष्टकमिदं राहुप्रीतिकरं परं यः पठे शृणुयाद्वापि राहुर्दोषैर्न शोन्वितः केतुर्नामान्यथो वक्षे जावाले शृणु भक्तितः
श्रीकेतुस्तोत्रम् संहिकेयो धूमनामा दीर्घांगो बहुरूपवान् स्कंधरूपतनुः केतुर्महाभीमग्रहो ग्रहः शेषग्रहाख्यो नवग्रहश्चेति द्विजोत्तमा केतूनांचारुनामानि कथितानि मया तव केतुप्रीतिकराण्याहुः पुत्रसम्पत्प्रदानि च नवग्रहाणामेते वै स्तवाः सर्वे निरूपिताः पुण्याः पापहरः सर्वे श्राव्यः पाद्या प्रयत्नतः नवग्रहस्तवाध्यायं यः पठेत् प्रातरुत्थितः प्रदक्षिणाः ग्रहास्तस्य सूर्यचन्द्रादयो द्विजा धनं धान्यां धरां धर्मं कीर्तिमायुर्यशः श्रियं पुत्रान् पौत्रान् शुभां भार्यां गोविन्देनतिमुत्तमाम् अन्तकाले च गङ्गायां मरणं ददते ध्रुवं दुःस्वप्ननाशनाः सर्वे ज्ञातिषैष्ट्यप्रसाधकाः पितॄणां प्रीतिदा एते नवग्रहमहास्तवाः। श्रीविष्णोः सतनाम स्तोत्रम्। नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोधरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलीक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानं कूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णु सायुज्यमवाप्नुयात् चन्द्रायणसहस्राणि कन्यादानि शतानि च गवां लक्षसहस्राणि मुक्तिभागी भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः।